सौन्दर्यलहरी शिवः शक्त्यायुक्तो यदि भवति शक्तः प्रभविदुं न चेत् एवं देवः न खलु कुशलः स्पन्दितुमपि अधस्त्वाम् आराध्यां हरिहर विरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथम् अहृद पुण्यः प्रभवति तनीयां सम्पांसुं तव चरण पङ्गेरुभवम् सञ्जिन्वन् विरजयति लोकान विगलम् भगत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनं भजति हसितो धूलन विधिम् अविद्यानाम् अन्धस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तभगमगरन्धी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवदगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया दभयात्रादुं दातुं फलमपि च वाञ्छा समधिगं शरण्ये लोकानां तव हि चरणौ एव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिवुमपि क्षोभमनयद स्मरोऽपि त्वां नत्वा हृदिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महदाम् धनुः पौष्पं मौर्वी मधुगरमयी पञ्चविशिखाः वसन्तः सामन्दः मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामभि कृपाम् अभां गाते लब्ध्वा जगदिदम् अनङ्गो विजयदे क्वणत्काञ्जीदामा करिकलभकुम्भस्तननदा परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशं श्रीणिमभि दधाना करतलैः पुरस्तादास्तां नः पुरमधिदुः आहो पुरुषिगा सुधा सिन्धोर्मध्ये सुरविडविपाडी परिवृदे मणिद्वीपे नीपो पवनवधि चिन्तामणिगृहे शिवागारे मञ्चे परमशिवपर्यङ्गशि निलयां भजन्ति त्वां धन्याः कतिजन चिदानन्दलहरी महीमूलाधारे कमविमणिपूरे कुदवहं स्थितं स्वाधिष्ठाने हृदिमरुदम् आकाशमुपरि मनोविभ्रूमध्ये सकलमभिभित्त्वा कुलपथं सहस्रारे पद्मे सहरगसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ती पुनरविरसाप्नाय महसः अवाप्य स्वां भूमिं भुजगनिभम् अत्युष्ठवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरभि प्रभिन्नाभिः शम्भोः नवविरविमूलप्रगतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः श्रीमहादेव्यै नमः।